ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषेः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताब्जैर्दधतीं घनान्तविलसच्छीतांशुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनी ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपते त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् तावेव सूर्यतां तद्वत् अधिकारं तथैन्दवं कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्बह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्या पराजिताः हृताधिकारास्त्रिदशाः ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथा पत्सुस्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापद इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवो देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै
देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शुद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कांतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु
लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्रे भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। क्षितिरूपेण या कृत्स्नम् एतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरै पूर्वमभीष्टसञ्च्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सानः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापद या साम्प्रतं चोद्दधत दैत्यतापितै अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदौ भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौ तो ये जाह्नव्या नृपनन्दन साब्रवीत्तान् सुरान् शुभ्रो भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः। शरीरकोशाद्यतत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णाभूत् सापि पार्वती कालिकेति समाख्याता
हिमाचलकृताश्रया ततोम्यकां परं रूपं विभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीवसुमनोहरा काप्यास्ते श्रीमहाराज भासयन्ती हिमाचलं नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर स्त्रीरत्नमतिचार्भङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः विमानं हंससंयुक्तम् एतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतं निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धे मालामम्लानपङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्रावितिष्ठते तथायं स्यन्दनवरो यः पुरासीत् प्रजापते मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वया हृता पाशस्सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातय बह्निरपि ददौ तुभ्यम् अग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते श्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्यामासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां तत प्राह श्लक्ष्णं मधुरया गिरा दूत उवाच देवी दैत्येश्वर शुम्भ त्रैलोक्ये परमेश्वर दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागत अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यारी स यदाह शृणुष्वत मम त्रैलोक्यमखिलं मम देवावशानुगा यज्ञभागानहं सर्वान् उपाश्नामि पृथक् पृथक् त्रैलोक्ये वरत्नानि मम वश्यान्यशेषत तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं
क्षीरोदमथनोद्भूतम् अश्वरत्नम् ममामरैः उच्चैः श्रवससंज्ञं तत् प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गंधर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवि लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् मां वा ममानुजं वापि निशुम्भमरुविक्रमम् भजत्वं चञ्चलापाङ्गे रत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्ससे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गंभीरान्तस्मिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चिद्वयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं शूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहते यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोत्र निशुम्भो वा महासुर मां जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमांस्तिष्ठेत् अग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवान् वै युधि तिष्ठन्ति सम्मुखे देवि किं पुनश्री त्वमेकिका इन्द्राद्याः सकला देवा तस्थुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखं सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयो केशाकर्षण निर्धूता गौरवामागमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञामे यदनालोचिता पुरा स त्वं गच्छ मयोक्तं ते यदेतत् सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत् ओमिति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्मे देव्या दूतसंवादो नाम पञ्चमोऽध्यायः।